तानर्थपुष्पैः सुपूजितं भक्तानधम्बिनं देवं जगत्कारणमच्युतम् आविर्भूतङ्गरट्यादो प्रकृतेः पुरुषात्तरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो राजपदगे नमो गणपतगे नमः प्रमदपदगे नमस्ते स्तम्भोदराय एकदन्ताय विनाशिने स्मशुदाय श्रीवरदमूर्तये नमो नमः। एतदुतर्वशिरो योगीते सब्रह्मभूयाय कल्पते सर्वदा सुखमेतते सर्वविघ्नैः पात्यते सुपञ्चमहापादपूर्व पादकात्मुच्यते सायमदीयानो भावन्नाजगति आदरदीयानो रात्रिकृतं भावन्नाजगति सायं राजप्रयुञ्जानो पापो पापो भवति धर्मार्थकामी मोक्षं च विन्दति। हितमथर्वशीरसमसस्यागणधेयं योग्यति मोहा आधास्यति स्वभापीयान् भवति सहस्रावर्धनाद्धिम्यं काममतीते तं तमनेन साधयेत् अनेन गणपतिमुपषुञ्जति स्वाग्नि भवति चतुर्थ्यामनस्नं जपति सुविद्यावान् भवति इत्यदर्पणवाक्यं ब्रह्माध्याचरणं विद्यात् अविवेदि कदाचरेति यो भूराङ्गुलैरजति शवैश्रवणोपमो भवति यो लाजैरजति सुयशोवान् भवति सुमेधावान् भवति यो मोदकसहस्रेण गजति स्वांशितफलमवाप्नोति यस्सा च समुद्भरजति सर्वं लभते अष्टोभ्यामान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यगृहे महानद्या प्रतिमा समितौ वा युक्त्वा शुद्धमन्दिरो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सर्वविद्भवति एवं वेद इति उपनिषत्। भद्रङ्गरणे विशृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः श्रैरङ्गैः तुष्टुवागुंसस्तनूभिः विषेमदेवहितं परवरदसर्वजम्यमहमाने स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं गौं गणपतये परवरदसर्वजम्यमहमाने स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं गौं गणपतये परवरदसर्वजम्यमहमाने स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं गौं गणपतये परवरदसर्वजम्यमहमाने स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं गौं गणपतये वरवरदसर्वजम्यमहमाने स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं गौं गणपतये वरवरदसर्वजम्यमहमाने स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं गौं गणपतये ओम श्रीं ह्रीं क्लीं गौं गणपतये वरवरदसर्वजम्यमहमाने स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं गौं गणपतये वरवरदसर्वजम्यमहमाने स्वाहा स्वाहा। ओम स्वाहा महागणपतये वौष। निवेदयामि समर्पयामि। ओम वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्नि प्रचोदयात्। अग्नये नमः। कर्पूरनीराजनदीपं दर्शयामि। बलिप्रदागाम् अग्ने नमो वयं वैश्रवणाय कुर्महे मेकामान् कामकामाय विष्णोः कामेश्वरो वैश्रवणो ददातु। देराय वैश्रवणाय महाराजाय नमः। ब्रह्मादिपतिब्रह्मणोपतिब्रह्म शिवो मे सदा शिवो नमो हिरण्यभागवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यकुलके प्रजापतये उमापतये पशुपतये नमो नमः। नाभेदे नमो नमः। हरि ओम्। वर्धमानः यथा महितो एकदन्तमुपास्महे। ओम नमो भ्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्मद्गोदराय एकदन्ताय विघ्नविनाशिने वसुदाय श्रीवरदमूर्तये नमो नमः। वयं दुर्वामहानुगन्धधूपमाग्रापयामि। ॐ माद्भिर्गावो भवन्तु नः मधु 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 महानिवेद्यं निवेदयामि। अनन्तरमाचमनीयं समर्पयामि। ओं स्कन्दाय नमः, ओं अव्ययाय नमः, ओं भूताय नमः, ओं दक्षाय नमः, ओं अध्यक्षाय नमः, ओं द्विजप्रियाय नमः, ओं अग्निगर्भक्षिते नमः, ओं इन्द्राश्रीप्रदाय नमः, ओं वाणीप्रदाय नमः, ओं अव्यागाय नमः, ओं सर्वशक्तिप्रदाय नमः, ओं सर्वदनयाय नमः, ओं सर्वरिप्रियाय नमः, ओं सर्वात्मकाय नमः, ओं वृत्तिकर्त्रे नमः, ओं देवाय नमः, ओं अनेकार्चिताय नमः, ओं शिवाय नमः, ओं शुद्धाय नमः, ओं बुद्धिप्रियाय नमः, ओं शान्ताय नमः, ओं ब्रह्मचारिणे नमः, ओं गजाननाय नमः, ओं द्वैमात्रकाय नमः, ओं निष्कृत्याय नमः, ओं भक्तविघ्नविनाशनामाय एकदन्ताय नमः, चतुर्भागवेमा चतुराय नमः, ओं शक्तिसंविदाय नमः, ओं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद शृण्वन्नोदकस्येदसादनं परशक्तिमहागणपतये नमः। पञ्चमुखकर्पूरनीराजनदीपं दर्शयामि। महापद्मशोभरि ओं राम वरसिद्धिविनायकस्थूललिङ्गाय वरसिद्धिविनायकस्थूललिङ्गमूर्तये वरसिद्धिविनायकस्थूललिङ्गेभ्यो नमः। मध्यावायनस्थापनसंविधानसंरोधं दिग्बन्धनवनदेन तावत्त्रयाणि నమస్కారముద్రాన్ని ప్రదర్శయ అర్ఘ్యం దత్తా కటంలో వారమతి ఓం సద్యో జాతం ప్రపద్యామి సద్యో జాతాయ why నమో నమః। భవే భవేనాదిభవే భవశ్రమాం భవోద్భవాయ నమః। వామదేవాయ నమో జ్యేష్ఠాయ నమః శ్రేష్ఠాయ నమో రుద్రాయ నమః కాలాయ నమః కలవికరణాయ నమో బలవికరణాయ నమో బలాయ నమో ఫలప్రమతనాయ నమః సర్వభూతదమనాయ నమో మనోన్మనాయ నమః। అఘోరేభ్యో దఘోరేభ్యో ఘోరఘోరధరేభ్యः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। रमणि ईशानः सर्वभूतानां सर्वभूतानां ब्रह्मा शिवो मे अस्तु सदा शिवो। सर्वमाघ्रापयामि आदीर्घावो भवन् पुनः मधु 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 निवेद्यं निवेदयामि अनन्तरमाचमनीयं समर्पयामि। ॐ नदत्र सूर्यो भाति न चन्द्रतारकं नेमा विद्युतो भान्ति कुतोऽयमग्निः तमेव बान्धवन भाति सर्वं तस्य वासः सर्वमिदं विभाति। कर्पूरनीराजनदीपं दर्शयामि।